नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शीर्षा नमामि नमामि देवं परं व्ययन्तम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदधुबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियं व्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शीर्षा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि नमामि विश्वसहितेरतं तं नमामि रूपापि बहूनि धत्ते यो विश्वगुप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहार्यकाव्यं तथागतिं लोकसदाशिवो यः आराधितो यस्य ददाति सर्वं नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शीर्षा नमामि नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमिडयम् उमाधवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरचित्पादपद्यं नमामि देवी मुखवादनानाम् इक्षाथमक्षित्रितयं य ऐक्षत् पञ्चामितिर्गन्धसुधूपदीपे विचित्रपुष्पैर्विविधैर्मन्त्रैः अन्नः प्रकारे सकलोपचारैः सम्पूजितं सोममहं नमामि सम्पूजितं सोममहं नमामि सम्पूजितं सोममहं नमामि।